उमा युवा सुभाषात् पर्वीतयागात् संश्रियान् भवति जायमानः तन्धीरासा कवयोन्यन्ति स्वास्थ्यो मनसा देवयन्तः शीतवातोषु तन्त्राणं लज्जायां रक्षणं परं देहा अलङ्करणं वस्त्रम् अतः शान्तिं प्रयच्छ मे वस्त्रं समर्पयामि भगवते श्रीमन्महागणाधिपतये नमः वस्त्रांगाच्वनीयं सन्नो देवीरविश्यापो भवन्तु पीतैः संजोरविस्वन्दुना वस्त्रांगाच्वनीयं तदन्ते गन्धं चन्दनं श्रीमन्महागणाधिपतये नमः श्रीखण्डचन्दनं दिव्यं गन्धाढ्यं सुमनोहरं विलेपनं सुरश्रेष्ठ चन्दनं प्रतिगृह्यताम् मङ्गलमूर्तये नमः चन्दनं विलेपयामि तदन्ते पुष्पं समर्पयामि चोखदे प्रतिमोदध्वं पुष्पवतीः प्रसूवरीः अस्वाय सजित्परी विरुधा पारैष्णवः मल्लिकादेषु गन्धेनि मालत्यादिनि प्रभो मया ऋतानि पूजार्थं पुष्पाणि प्रतिगृह्यताम् पुष्पं समर्पयामि पुष्पमालां च समर्पयामि तदन्ते धूपम् उमा ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः उरूददशजद्वैश्यपद्भ्याग्वं शूद्रो अजायत वनस्पतिर्षोद्भूतो गन्धाढ्यो गन्धोत्तमाग्रेयः सर्वदेवानां धूपोऽयं प्रतिगृह्यताम् भगवते श्रीमन्महागणाधिपतये नमः जगदम्बिकायै नमः गौर्यै नमः चन्दनस्य महत्पुर्यं पवित्रं पापनाशनम् अक्षतपुष्पाणि गृहीत्वा चन्दनस्य महत्पुर्यं पवित्रं पापनाशनम् आपदामहर्ति नित्यं लक्ष्मी तिष्ठति सर्वदा हरिः ओं स्वस्ति नः इन्द्रो वृधर्नवाः स्वस्ति नः पूषा विश्ववेदावतीनस्तारिक्षो ओषधयः शान्ति वनस्पतयः शान्तिः विश्वे देवा शान्ति ब्रह्म शान्तिः शान्तिः शान्तिरेव शान्ति रामा शान्तिरेधिः यतः समीहसे ततो पुरुषः सजातो अतिर्जिता पश्चात् भूमिमथो पुरः भगवते श्रीमन्महागणाधिपतये एक मिनट